ॐ विष्णुपदाय कृष्णपृष्ठाय भूतले वेदान्ता स्वामीति नामिने नमस्ते सरस्वते देवे गौरवाणि प्रचारिणे तुमरारी तास्तकरकतारिणे नमस्ते सरस्वते देवे गौरवाणि प्रचारिणे निर्विशेषा शून्यवादी आशक्तारिणे कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्तवृंद कृष्ण चैतन्य प्रभु गौरंगा जय निताय गौरंग जय निताय गौरंग जय निताय गौरंग निताय गौरंग जय निताय गौरंग गौरंग जय निताय गौरंग ईश्वरः परमः कृष्णः सच्चिदानंद विग्रहः अनादिरादिर्गोविन्दः सर्वकारण कारणम् चिन्तामणि प्रगर सद्मसुकल्पवृक्ष लक्षावृतेषु सुरवीर विपालयन्तम् लक्ष्मी सहस्रशतसंभ्रम सेव्यमानम् गोविन्दमादिपुरुषं तमहं भजामि वेणुं क्वणन्तमरविन्ददलायताक्षम् बर्हावतां समसिताम्बुधसुन्दराङ्गम् कन्दर्पकोटिकमनीयविशेषशोभम् गोविन्दमादिपुरुषं तमहं भजामि आलोलचन्द्रकलसद्वनमाल्यवंशी रत्नांगदं प्रणयकेलिकलाविलासम् श्यामं त्रिभङ्गललितानियतः प्रकाशम् गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ते पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सदुज्ज्वल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम्
आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तौ गोविन्दमादिपुरुषं तमहं भजामि पन्थास्तु कोटिशतवत्सरसम्प्रगम्यो वायोरतापि मनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्र पतसंयविचिन्त्य तत्त्वे गोविन्दमादिपुरुषं तमहं भजामि येकोऽप्यसौ रचयितुं जगदण्डकोटिं यच्छक्तिरस्ति जगदण्डजयाय दन्तः अण्डान्तरस्थपरमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितधियो मनुजास्तथैव सम्प्राप्य रूपमहिमासनयानभूषाः स्तुत्यैर्यमेव निगमः प्रतिथैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मय रसा प्रतिभाविताभिः ताभिर्य एव निजरूपतया कलाभिः गोलोक एव निवसति अखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनच्चुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिसुकलाकलनेन तिष्ठन् नानावतारमकरोद्भुवनेषु किन्तु कृष्णः स्वयं समभवत्परमः पुमान्यो गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रभा प्रभवतो जगदण्डकोटि कोटिष्वशेषवसुधादिविभूतिभिन्नम् तद्ब्रह्म निष्कलमनन्तमशेषभूतम् गोविन्दमादिपुरुषं तमहं भजामि माया हि यस्य जगदण्डशतानि सूते त्रैगुण्य तद्विषयवेदभितायमाना सत्त्वावलम्बि परसत्त्वविशुद्धसात्वम् गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मय रसात्मकया मनस्सु यः प्राणिनां प्रतिफलं स्मरतामुपेत्य लीलायितेन भुवनानि जयत्यजस्रम् गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि निजधाम्नि तले च तस्य देवी महेश हरिधाम सुतेषु तेषु ते प्रभावनिशया विहिताश्च येन गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थितिप्रलय साधन शक्तिरेका छायेव यस्य भुवनानि बिभर्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा दधि विकारविशेषयोगात् सञ्जायते न हि ततः पृथगस्ति हेतोः यशमुदामपि ततः समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपार्चिरेव हि दशान्तरमभ्युपेत्य दीपायते विवृतहेतु समानधर्म यस्तादृगेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यः कारणार्णवजले भजति स्म योगा निद्रामनन्तजगदण्डसरोमकूपः आधारशक्तिमवलम्ब्य परां स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिश्वसितकालमथावलम्ब्य जीवन्ति लोमविलजा जगदण्डनाथाः विष्णुर्महान् स इह यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्वान् यथा स्म सकलेषु निजेषु तेजः स्वीयं कियत् प्रकटयत्यपि तद्वदत्र ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिधाय कुम्भा द्वन्द्वे प्रणाम समये सगणाधिराजाः विघ्नान् विहन्तु मलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्मही गगनमम्बुमरुद्दिशश्च
कालस्तथात्ममनसीति जगत्त्रयाणि यस्माद् भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि। यच्चक्षुरेश सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेष तेजाः यस्याग्नया भ्रमति संभृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि। धर्मोऽथपापनिचयः श्रुतयस्तपांसि ब्रह्मादिकीटपतगावदयश्च जीवः यद्दत्तमात्र प्रकट प्रभाव गोविन्दमादिपुरुषं तमहं भजामि। यस्त्विन्द्रगोपमथवेन्द्र महोत्स्वकर्मा बन्धानुरूप फलभाजनमातनोति कर्माणि निद्रहति किन्तु च भक्तिभाजाम् गोविन्दमादिपुरुषं तमहं भजामि। यं क्रोधकामसहज प्रणयादिभीति वात्सल्यमोह गुरुगौरव सेव्य भावैः सञ्चिन्त्य तस्य सदृशीं तनुमापुरेते गोविन्दमादिपुरुषं तमहं भजामि। श्रियः कान्ताकान्तः परमपुरुषः कल्पतरवो ध्रुमा भूमिश्चिन्तामणि गणमयी तोयममृतम् तथा गानं नाट्यं गमनमपि वंशी प्रियसखी चिदानन्दं ज्योतिः परममपि तदास्वाद्यमपि च स यद्रक्षीराब्धिः स्रवति सुरभिव्यश्च सुमहान् निमेषार्धाख्यो वा व्रजति न हि यत्रापि समयः भजे श्वेतद्वीपं तमहमिह गोलोकमिति यम् विदन्तस्ते सन्त्राशिति विराजचारा कतिपये हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम
గ్యాదర్ అయ్యాము. వాటి గురించి మనం ఇప్పుడు ఏం చేసుకున్నాం ఫెస్టివల్ సెలబ్రేషన్ వాటి గురించి కాస్త డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తారు మన ఈ సింహం సందర్భంగా. హరే కృష్ణ. Lo una puta me pago. హరే కృష్ణ.